विद्यामूर्तिं हयग्रीवं शब्दार्थज्ञानलब्धये अमृतात्मादमेघाभम् अमृताहरणं विभुं पाञ्चरात्रागमाचार्यं वन्दे वैकुण्ठभूपतिं विश्वक्सेनं ददातार्क्षं भरद्वाजपिञ्जलं वसिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् अस्मद्गुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः अस्मत्परसर्वेष्टिगुरुभ्यो नमः अस्मत्परमेष्टिगुरुभ्यो नमः। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रयेत्। गोविंद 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 अस्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयप्रार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराह क्षेत्रे सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुर्याग्रहारे अस्मिन् वर्तमाने व्यावहारिकचान्द्रमानेन प्रभवादिषष्टिस्त्री विजयाभ्युदय नाम संवत्सराणामध्ये मंगलकर शोभकृतनाम संवत्सरे उत्तरायणे वसंत ऋतु वैशाखमासे कृष्णपक्षे त्रयोदश्यां शुभऋतौ वासरः सौम्यवासरयुक्तायां शुभनक्षत्रां रेवती नक्षत्रयुक्तायां श्रीविष्णुयोगकरण शुभयोग शुभकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभऋतौ श्री भगवदाज्ञया भगवत्प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थम् अस्य यजमानस्य गोत्रोद्भवस्य అందరూ మీ పేరు గోత్రం స్మరించుకోండి. మీ పేరు, మీ పిల్లల పేర్లు, భార్య పేరు, అందరి పేర్లు స్మరణ చేసుకోండి. எல்லாரும் உங்களோட பேரு गोत्रम स्मरण பண்ணிக்கோங்க. नक्षत्रम पेरू राशि एल्ला स्मरण பண்ணிக்கோங்க. आपका गोत्र नाम स्मरण कीजिए. ममा बोलिए सब लोग. ममा जपंडी. ममा क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम सकल कल्याण समृद्ध्यर्थम महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम विशेषतः మీరు ఏ సంకల్పం చేసుకొని వారికి ఈ కళ్యాణోత్సవం నిర్వర్తిస్తున్నారు అంటే ఏదైనా కోరికతో కానీ లేదా మొక్కుబడిగా అమ్మవారికి ఈ యొక్క కళ్యాణోత్సవం చేయించి తెలుసుకుంటే అది ఒకసారి సంకల్పించుకోండి. எதனால இந்த கல்யாணோற்சவத்தை நீங்கள் संकल्पம் பண்ணீங்களோ பண்ணிட்டுருக்கீங்களோ அது ஒரு வாட்டி மனசில் प्रार्थना பண்ணிக்கோங்க. किस कामना के लिए आप ये उत्सव कर रहे हैं उस कामना का मन में प्रार्थना कर लो. ममा बोलिए. ममा मनो उभीष्ट फल सिद्ध्यर्थम महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम श्री अलर्मेल बंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम आचार्य अनेन सहायेन कारयिष्ये. अलमेल मंगवर्ध गोविंदा गो.
मन्दमादे तत्संयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातवेगजं सन्नोऽस्तद्विपदे संचतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। देव्याध्वर्यो आगतघरतेन सूर्यध्वजा यज्ञघ्यसमं जाते तं रत्नदायं वेणस्तोदयच्छिद्रं देवानाम् आनैलाभिर्विदधेर्दत्तविद्वानारत्तविदा देवयेतो अभयदायुवामच्छादा विश्वं जगादपित्रेमानीषा यदत्तगच्छाविद्मगन्नुदगाभिदोर्या सर्वं तयन्त्रदेवते विश्वदर्दोर्या विश्वमाभाजरोजनं तत्सौर्यदेवत्तं नमायत्वं मध्यागतौर्विदाभ्यदन्याभारा वेदयक्तवेदसद्धादाद्रात्रेवादत्परदेजमत्मये तन्मित्रश्चवरोणञ्चाभिचक्रसूर्योरवङ्गणसेद्यौरपत्ते अनन्तमन्यद्रजादत्यपादक्षमन्यद्धरतः सम्भारन्ते आदितोर्यपलादित्यमहा आदि महत्ते ततो माहिमापानन्दते ध्यादेव महादि वत्सोर्यश्ववादा महादितत्रादेव महादि मन्नादेवानामधुर्यपुरोहितोपभज्योदरदाभ्यं श्रायन्दैवतोर्यं विश्वेदन्द्रस्य भक्षता ततोर्जाते जनामानवोजधात्पदेभागं न देमा अद्यादेवावुदिता सूर्यस्य नरग्र आधपुरदानरावत्यात् तन्नामित्रो वरुणो मामहन्तामदेतिस्यन्धपृथिवे उदद्यौः आकृष्णेन रजादावत्तामानो निवेदयन्नमृतं मत्यञ्च हिरण्ययेन सवितारथेन देवो जानाति भुवानानि पश्यन् समास्त्वाग्नऋतवो वर्धयन्तु संवत्सरार्षायो यानि सत्या सन्दिव्येनादितिरोचरेण विद्वाः प्रतिदस्ततस्तः
सङ्केध्यत्वाग्ने प्रजाबोधैरमुज्यादमहते सौभागाय माचार्यदुपदत्तादेग्ने ब्रह्मानध्ये सदस्तन्तु मान्ये त्वामग्ने वृणदे ब्राह्मणाय वो अग्ने संवराणे भवानः सपत्नहानो अभिमाददित्यस्वे गये जाहृग्यप्रायच्छन् एवाग्ने अधिदारयारयं मात्वानिक्रन्वोर्भजितोऽनिकारिणाः शक्रमग्ने दुयमामतुभ्यामुपसत्तावर्धतां ते अनट्टतः क्षत्रेणाग्ने त्वायुत्सङ्गरावत्वमित्रेणाग्ने मित्रदेयतस्वा प्रजातानां मध्यमत्ताये ध्याज्ञामग्ने विहव्यो देदिः अदनिभवदित्वधोज्यमध्यरादमग्ने विद्वाज्ञे दुहितादहत्वाधत्मभ्यज्ञसगभेरग्रयन्दाः अनाभृत्या जातवेदा अनेकृता विरालग्ने क्षत्रवृद्धेदिः विश्वाधा प्रपञ्चन्मानोषेर्भयस्तिवाभिर्भज्यवरे पाहिनो हृदे जगत्पदेदवेदर्पोदये नख्यदग्रसेदंसन्धराख्यदग्रदेशाधि वर्धेनं महते सौभागाय विश्वाय नमो वदन्तु देवाः अमात्रा भूयाददयत्यमध्यप्रगत्पदे अभिदत्ते रमुञ्जः प्रत्योहतामस्मिनामत्युमस्मात् देवानामग्ने विषदाददे उद्वयन्दमादस्वरित्वपश्यन्तौत्तारम् देवं देवत्रासूर्यमगन्मज्योतिरुत्तमम् समिद्धो अञ्जन्कृतारं मतेनाङ्कृतमग्ने मधो मत्पिन्वामानः वाजेवः राजनं यातवेदो देवानां वक्षप्रयमाददस्तम् हृदयनाङ्गं तथा देवयानां प्रजानन् वाज्यप्रेतदेवान् अनस्वादत्ते प्रतिदस्सतं भाग्यस्मस्मै यजमानाय हेभ्यस्यादिवन्दस्याजन्नादस्याजनान्यज्जदत्ते अन्यस्वादेवेर्वदोभिद्दजोषाप्रेतं वह्न्यं वहदजातवेदाः तीर्णं परगस्तुष्टरे माजुषानोर्भदप्रथमानं पृथिव्यां देवेभ्यस्तमलेदजोषास्योनं ग्रह्णासो विदेदाधातो एतावो वस्तुफला वित्तरोपाविपक्षो विश्वयामाना उदासैः तस्मात्सुभामाद्वारो देवे सुप्रायणा भावन्तो अन्तरामित्रावरो नाचरं देवं यज्ञानामभिधं विधाने यासावाग्योदहिरण्यदो दल्पेरतस्तयोनार्घदादयामि प्रथमावाक्यदरदिनाः सुवर्णाः देवो पश्यन्तौ भुवानविश्वाः अभिप्रयं चोदनावामिमानाहोता राज्योतिप्रदिशदिशन्ताः आदित्येर्णो पारादेवट्टयज्ञदरस्वते जगरुद्रेर्नावेद विलोपाहोतामदोभिस्तजोषाः यज्ञनो देवेरमुदरदत्ता तोट्टा वीरं देवकामं जजानत्तोट्टसर्वाजायतः सरस्वाः तोट्टेदं विद्वं भानं व्यानभः कर्तारामहयक्षोदः अश्वागतेनत्मन्ना समग्ध उपादेवान् रदसप्पादायेत वनस्पतिर्देवलोकं प्राजानन्नग्निना हव्यास्वादितानि वक्षते प्रजापादेस्तपादावावृदानस्तज्जातदुषयज्ञमग्ने स्वाहावृतेन हविषाः पुरोगाजायिताद्य अविरादन्तु देवाः केतं कृण्वन्ना केतवेपेदमर्यापेदे यथाः ये मोदस्य
भवत्येव भवति प्रदेकं यद्धर्मयादे समदामुपस्थे अनाविद्यादन्नायत्वज्ञादत्तावर्मानो महिमाभिवर्तो धन्वानागा धन्वानाजन्याय मधन्वानादेव्रास्तमदाजयेम धनसद्रारपगामं कर्णादधन्वाना सर्वा प्रतिधाजयेम देवादरं सेतमाने वयोधामादेवापुत्रं वेपदापस्ते अपरित्रान् विद्यदाग्रदं विधाने आश्रयमे विस्फुरन्ते अमित्रान् वक्षन्ते वेदागाने गन्धकर्णं प्रयङ्गदकायं परिणध्वजहना योगेवदन्ते विददादसंप्रज्ञा यज्ञसमाने पारयन्ते अहेरिवभोगे प्रियेदिवाहं जाया एतिं पारिबाधामानः अस्मघ्नाविद्वाभयमान् विद्वान् पुमान् पुमाख्यसंवरे पादविद्वदाः भक्वेनां पिता भगवरस्य पुत्रस्य त्यागनादिसमानावगत्य विरजसन्धाप्रदानात्तमाः पृष्ठेर्नश्चोरेति प्रदोदः सुपर्णं वच्चे प्रकोच्यादन्तो गोप्तन्नद्धावदति प्रदोदः यत्राररस्तं च विदत्रान्ति तत्रात्मं भवितावत्सर्वायज्ञदन् वनस्पते भीष्मं भूयात्मसागा प्रतरानस्य वीराः गोभिः सन्नद्धोदवेलयत्वास्तादेदेदजत्वानि तदेदत्तन्नयति वाजनः पुरो यत्रा यत्र कामयादेन्द्रारतेः अभेदो नाम महिमानं प्रणयतमनः पश्चादनो यच्छन्तरत्मयाः आयं गन्धसान्वेषां जघना उपाजघ्नते अस्वाजनिष्पदे तस्वादमञ्चोदय उपस्मादय पृथिवे तद्यां वृद्धादे मनोधां वृष्ठेदं जगादे वेदान्तवेदजोरिन्द्रेण देवीं दूरान्तवीजो अपादेशत्रून् यदक्रान्तप्रथमं जायामानवज्जांसमुद्रातवासुरेशात् बाहो महेशान्ते अर्वन् यमेन दत्तं धृतजेन मायनगिन्द्रायणं प्रथमोऽध्यादिष्टते नन्दर्वास्तरधनामागभ्रास्तोरादत्संवदभो अदेजमोऽध्यादित्यार्पन्नजत्रदाज्ञेन व्रतेन अधिसोमेन समजामिवृत्ताहस्तेत्रेणेधिविबन्धानानि त्रीणेदाहुर्धिविबन्धानानि त्रीण्यप्सु त्रीण्यन्तमुद्र उदेवामेव रोनक्षान्यत्रादाहुपारं जनित्रम् इमादेवाजन्नभमाध्यानानि इमादपानाङ्गजनतर्निधाना अत्रादेवत्राराधनावत्यमृत्तयाभिरक्षन्ति गोपाः आत्मानं देवाया राजानामुपोध्यापतयन्तं पतङ्गम् शिरापद्यं पदवज्जगाभिररणभिर्जगामानं पदत्रे अज्ञादेरूपमुत्तममापद्यं जगेशमानमिषापदेयोः यदा देवत्तो न भोगमानलादित्यजिष्टोषाधिरजयः अनद्वारथो अनुमर्योर्वन्नदावो न भगङ्कनेन अनुव्रातादज्जमादक्षमे शरणो देवामामिरे वीर्यं दे हिरण्यशृङ्गयोज्जपदमनोजभावरयन्द्रासीत् देवायुधस्य विरद्यमाजन्योर्वन्दं प्रथमो अध्यदष्टते एवमान्दादच्चरेकमध्यमादस्सज्जदोरानादो दिव्यादो अध्याः अग्रदाये वज्रेणदो यादन्ते यदाक्षरद्धिव्यमत्तमत्ताः तवतरेरं पदयक्ष्वरवन्तवाजित्तं वादाय भद्रदेवान् तव शृङ्गाय
यद्धोराणाचरन्ते उपप्रागाद्यशानं वाञ्चर्वादेवत्रिजामनासादिध्यानः अजपुराणीयते रामेरत्यानो पश्चात्कवयो यन्तिरेभाः उपप्रागात् परमं यत्तदत्तमर्वाौ अच्छापितरं मातरं च अद्या देवाञ्जुष्टातमोहगम्या अथादेवाद्यानि समिद्धो अद्य मनोरोदरो न देवो देवान्याधिजातवेदः आगवः चिकित्वान्तोदः कविराजप्रदेताः तनो न पात्पदरदज्जयानान्मुद्धामञ्जान् स्वादयायुजिह्वा मन्मानि देवरजयज्ञवृन्दं देवत्रीजागुणज्ञध्वरन्नाः नरादज्ञदज्जमहिमामेषामुपस्तोषामयजदज्ञायज्ञैः येदुक्कदा वस्तुजायोजयन्तान्तुदेवाभयानि हव्या आजिह्वान एन्द्यो वन्दज्जायाज्ञे वचोभिस्तजोषाः त्वं देवानामदयक्वहोदायेनान्यक्षितो यजेयान् राजेरं परगे प्रतिधा पृथिव्यावस्तोरस्यावृज्यते अग्रे अन्नाप्रसदेविधरं मरीयो देवेभ्यो अदेदेश्वानम् यजस्वदेरुर्भयावित्रायन्तां पृथिभ्यो न जनाय शुम्भामानाः देवी यद्वारोर्गदेर्विद्यमिन्वा देवेभ्यो भवदतु प्राजनाः आयुष्मयन्ते जदेवुपागे उषासानत्तादत्तान्योनौ दिव्ययोगाने बृहदेतो रुक्मेऽधिश्रियज्ञादुक्रभिषं ददाने देव्याहोदारा प्रथमाधुवाचामिमानायज्ञं मनोजो यजद्धै प्रचोदयन्ताविदधेषुकारो प्राचीनं ज्योतिप्रतिधादिशन्ताम् आनो यज्ञं वारादेतो यामेत्तामनुष्यदेतयन्ते विश्वो देवेर्बर्हिरेदग्गस्यो नग्गादरस्वते स्वपादस्तुदन्तो येमेऽद्या वा पृथिवी जनित्रे रूपैरभिज्ञसद्भुवानानि विश्वाः तमज्जोदर्शितो यजेय
प्राचीनं वर्गे प्रतिधाः पृथिव्यावृत्यते अग्रे अह्नाः यो प्रददे पितरं वरेयो देवेभ्यो अदिदयस्योनं गजस्वदेरुर्वया विश्रायन्तां पदेभ्यो नजराय शुम्भामानाः देवी यद्वारो प्रगतेर्विश्वमिन्वा देवेभ्यो भवतु सुप्राजनाः आयुष्वयन्ते गजते उपाहाके उषाधानत्ता सततान्योनौ दिव्ये जोषाने प्रगते सोरुक्मे अधिश्रियज्ञशुक्रभिषं दधाने देव्याहोदारा प्रथमाधुवाचमिमाना यज्ञं मनोषो यजध्ये प्रचोदयन्ता विदधे विकारो प्राचीनं ज्योतिप्रतिदादिसन्ता आनो यज्ञं पारादे दोजामेऽत्विलामणश्रुतिः चेतयन्ति तिस्रो देवीर्बर्हिरेदग्गस्यो नग्गदरस्वते स्वपादस्वदन्तो यजिमेऽद्या वा पृथिवी जनित्वे रूपैरभिग्गसद्भुवानानि विश्वाः तमज्जोदर्शितो जजीयान् देवं दोट्टारमः यक्षि विद्वान् उपावासृजत्मन्याः समञ्जन् देवानां पाथा ऋतुथा अवेग्गषे वनस्पतिः समिता देवो अग्निस्वदन्त हव्यं मदो नागतेन सद्यो जातो व्यामेदयज्ञमग्निर्देवानामभवत्पुरोगाः अस्य होतप्रतिश्रुतस्य वाचिस्वाहा गतज्ञ अविरादन्तु देवाः अग्नये गायत्रा यत्र वृतेराधं तराजाट्टागापालचन्द्रा यत्रेष्टो भाजमञ्जदसाय वारादाये गाददगपालो विश्वेभ्यो देवेभ्यो जगते सप्तदशेभ्यो वैरूपेभ्यो द्वादशकपालो मित्रावरुणाभ्यामानुष्टुभाभ्यामेकविघ्नसाभ्यां वैराजाभ्याम् बृहस्पदाये पान्तायत्र नवायादक्पराज जरुद्जा मित्र ओष्णेहायत्र यत्र गदाय रैवताय द्वादशकपालप्राजापत्यच्चरुरदित्यै चरुरग्नये वैश्वानराजद्वादशकपालो नो मत्या अष्टाकपालः आग्नेयकृष्णङ्ग्रे वत्सारत्वते मेषे बभ्रसौम्य विष्णोभारगत्पद्मशिल्पो वै त्वदेवः ऐन्द्रोर्णो मारुतः कल्माषा ऐन्द्राग्नः सग्गाहेतो दौरामो वारुणकृष्णयगादिपेत्वाः अग्नजनेकवदे रोहिताञ्जरणड्वाणदोरामोदमित्रो सौराजतनाभि वै त्वदेवो विसङ्गोतो भरौ मारुतः कल्माषाग्नेयकृष्णोजस्सारस्वते वारुणपेत्वाः अस्य जराजोदमामरित्राच्युद्धो माधो अग्नयपावकाः तुजेयस्त्राजो भरण्यवो वनर्षदो वाजवो न सोमाः अराजो धूमगे तव वादजोत उपद्यमे यथान्तवता अग्नयाः यजानो मित्रावरोणाय देवान् आग्नेयक्षिष्वन्तमम् इक्ष्वाहिदे बहुदामावस्वामग्नेरतिरेव योदा पूर्वस्यादः द्वे विरोपेदरदस्वध्ये अन्यान्या वत्समुपाधावयेते हरेरन्यस्यां भवादिस्वधावान् न्यस्यां ददृशे सुवच्चाः अयमे अप्राधमोधाय धातुर्विरोधायट्टोध्वरे श्वेड्याः यमप्रावानो मृगावो विरुचर्वणे रजत्रं विभ्रं विजयवीजे ीणे ददात्रे सहस्राण्यग्निं द्रग्गादज्जा देवानवाधपर्यन् औक्षरन् कृतेरस्त्रोणन् बर्हिरस्मादित्योदारण्यासादयन्ताम् मूर्धां दिवो आरजं रोधिव्या वैश्वानरमृता जातमग्निं कविज्ञं सम्राजमतिथिं जानापात्रं जयन्त देवाः अग्निवत्राणे समिद्धः शुक्राहूतः विश्वेभिस्सौम्यमद्भग्नचन्द्रेण वायुना विभामिन्द्रदामाभिः आयुधेर्वपदन्ते जानत्सुरे दोनिषक्तं जौरभेके
अग्निश्रद्धामनभज्यं विवानग्रस्वाज्यं सूदयच्छ अग्निश्रद्धामहते सौभागाय तवज्जुम्ना तमानि सन्तो सुन्यात्पत्यग्रमसयममाग्रो नश्वशत्रो यथा महाग्रमसे स्वाग्हि मन्त्रदामर्कदोकैर्वा ब्रह्महे महेन स्वाश्यग्ने इन्द्रन्नत्सादवादा देवता वायुं प्रणन्ति राधा शान्तमाः द्वे अग्ने प्रियासस्तन्तु सूरयाः यन्तारो ये मघवानो जनाना पूर्वान्तयन्तगोनाः श्रुतिश्रुत्कर्मवह्ने देवैरग्ने तयावाभिः आसेदन्तपरगशे मित्रार्यमा प्रातर्यावानो अध्वरम् विश्वेषामते धरयज्ञयानां विश्वेषामते धर्मानुषाणाम् अग्निर्देवानामवावृणानस्तो नृळेको भावत जातवेदाः महोऽग्नेः सामिधानस्य सर्वण्यनागामित्रे वरुणे स्वस्ते श्रेष्ठे श्यामविदस्वे मनदत्तेवानामवोऽस्यावृणे आपश्चित्तर्यो न गावो नक्षं पतञ्जारितारस्त इन्द्रा याहि वायुर्नहितो नोच्छात्वग्रहि देवहृदयासे विभाजान् गावो गावतावतं महे यज्ञस्यारप्सुधा उपाकर्णा हिरण्या यदज्जलो नमुदितेनागामित्रोर्यमा सुवादेशभिता भगाः आशुदेशं जदश्रियज्ञोरोदश्चोरभिश्रियं रसादादेवं तं रत्नधारं भेणश्चोदयत् आदिष्टन्तं परविश्वे अभूषं श्रियोपधानश्चरधिश्वरोदिः महत्तद्वृत्तोऽसुरत्यनामा विश्वरूप अमृतानि दत्तौ प्रवो महे महिन्दामानाजान्तसोच्या विश्वानाराय विश्वाभुवे इन्द्रत्रयस्तस्माकग्रदहोमजस्ववारुणञ्जरोदादेशपर्यताः बृहन्नतिस्मयेषां भूरि सुप्तं प्रधस्वरोः येषामिन्द्रो युभासखा इन्द्रायमच्छन्दसो विश्वापर्वाभिः महाभिरोजाता इन्द्रावृत्रमारुणाच्छब्दाने प्रमाजनाममिनाद्वत्पानिधिः अहं व्यग्रसमुदग्वने अश्वाविद्येनाग्राम्याः कुतस्त्वमिन्द्रमाहेनस्तन्नेको जातर्पथेन्द्रायच्छा सम्रज्जते समरानश्च भारैर्भोजस्तन्नाभिभोजत्ते अस्मै महा इन्द्रोजवोजात कदा जनत्सरेराज कदा जनप्रयच्छते आदत्ता इन्द्राय वक्पनं तापय पूर्वं गोमन्दं दृक्सान् सकस्संये पूर्वपुत्रां महेन्द्रसकस्राधारां बृहदें दुदक्षन् इमां वेदयं प्रवारे महोमहे मध्यस्तोत्रे धरायुक्तानजे तमुत्सवेन प्रथवेदादासहेन्द्रं देवादस्सवासामधन्वन दिव्यान् प्रगद्देवदुधाम्यं मन्धास्तुतम् अविकृतम् वादाजोतो यो अभिरक्षादित्मनः प्रजा पूर्वपुरुधाराजते उदुत्यं जातवेदं देवं वाहन्ति केतवाः दृशेश्वाय सूर्यं येनापापगजक्षाधापुरण्यं सञ्जनाौ संवारणपत्यादे देव्याध्वर्यो आगादग्ररथेन सूर्यत्वजा मध्वा यज्ञस्य समञ्जाते तं रत्नधायं भेणश्चोदयच्छित्रं देवानाम् आनहिलाभिदधेणुदत्तविद्वानारत्तभिता देवजेतो अपि यथा युवानो मत्सादानो विश्वं जगादपि पित्वेमानीषा यदत्तगच्छा वित्रहन्मुदगाभिधूर्या सर्वं तदेन्द्रदेवसे तरणर्विश्वदर्दतो ज्योतिष्कृतादिसूर्या समाभासिरोचनं तत्सौर्यच्च देवत्वं नन्माहित्वं मध्यागतोर्विदादग्रसञ्जाभार यदेतयुक्तहरिदत्तदत्तादाद्रात्रीवादस्तरुदेजमस्मै तन्मित्रजबलोनस्याभिदक्षे सूर्यो रूपं गृह्णतेऽद्यौरुपस्ते अनन्तमन्यन्तृसादच्च पादकृष्णमन्यद्धरितः सम्भारन्ते वन्महान् आदिसूर्यबलादित्यमहान् आसि
महस्ते सतो महिमा भारत्यते जादेव महादे भट्टोर्यस्वमाद महादुरत्रादेव महादे मन्नादेवानां सूर्यपुरोहितोर्भुज्योतिरदाभ्यं सायन्देवदोर्यं विश्वेन्द्रस्य भक्षत वसो न जाते जनामानवोजासा प्रतिभागं नदेम तन्नो मित्रो वरो नो मामहं धामदे दस्यन्धो पृथिवी उदद्यो आकृष्टे मनजाधावत्तमानो निभेदयन् अमतं मर्त्यञ्च हिरण्येन सवितारथेन देवो याति भुवानानि पश्यन् प्रवावृजेषु प्रजा बर्हिरे कामा विश्वदेवभीरेदयाले निजामस्तोर्वजपूर्वोदं वायुपूषा स्वस्तयेन हित्वान् इन्द्रवायो बृहस्पतिं मित्राग्निं भूषणं भयम् आदित्यान् मारुतं घनम् वरुणप्राविदा भुवन् मित्रो विश्वाभिरोचभिः करादान्न सुराधातः अधीर इन्द्रैषां विष्णोऽथ जात्यानाम् इदामरुतो अश्विन तं रत्नदाजं वेणोच्चोदयद्ये देवासानहिलाभिर्विश्वे विश्वं मध्वमादश्चर्षणि दतः आग्नयन्द्रवरोणमित्रदेवाः सद्धप्रयन्तमारुतोदविष्णो रुद्रो सरस्वती इन्द्राग्ने मित्रावरुणादे दिग्गस्व पृथिवी अन्यां मरुतः पर्वताम् अपः वे विष्णुं पूषणं ब्रह्माणस्पतिर्मन्त्रं वदन्त्यं वे विष्णुं पूषणं ब्रह्माणस्पतिर्वगन्नु सग्गसग्गसभितारामोदये अस्मै रुद्रामेकनापर्वादादो रुद्रः देवराहुतो सजोषाः यस्सग्गादादयस्तु पदेदाये भद्रयन्द्रज्येष्ठास्मान् आवन्तु देवाः अर्वाञ्चो अद्याभवताय जत्रावो आधिपयामानो व्ययम् त्राध्वन्नो देवानुजरो मृगस्य त्राध्वं भक्तादामुपदो यत्राः विश्वे अद्य मरुतो विश्वावोते विश्वे भवन्तोक्तजत्वमिद्धाः विश्वेनो देवावदामन्त विश्वामस्तुद्रवीणवाजो अस्मै विश्वे देवा शृणुते मग्गहवं मे ये अन्तरिक्षेजवपद्यविष्ठा ये अग्नजग्वावदभायत्रात्मन्बर्हिरे मादयध्वम् देवेभ्यो हि प्राथमं यज्ञयेभ्यो दत्त्वग्गसुपसे भागमुत्तमम् आदिद्धामानग्गसुपितर्यो रेणो जेनादेविदामानोषेभ्यः प्रवायो मच्छा बृहते मानेषा बृहद्रायं विश्ववारग्गरथप्रां दुदद्यामानजितपत्यामान कविः कविमे यक्षसि प्रयुज्य इन्द्रावायो मे सुता उपप्रजाभिरागतम् इन्द्रावो वामुदन्तिः मित्रग्गाहो वे बोधदक्षं वरोणं च रजादाहम् धियं गताधेयज्ञसाधन्त दस्राजुवागावस्तुतानाहत्या वृत्तपरेहिलः आयादग्गरुद्रवर्तने तं रत्नदायं वेणश्चोदयते विदद्धते सरमारुग्गमग्नेर्महिबाधः पूर्व्यग्गसत्यग्रहः अग्रन्वे सुदत्यक्षारानामच्चारवं प्रथमाजानदीकान् नायस्पदमवेदन्नन्यस्माद्वेद्वानरात्पूरहेतारामग्नेः येमेणमवृतन्नमृता अमर्त्यं वयस्वानरं क्षयित्रादित्याय देवाः उग्रावे घनिनामृता इन्द्राग्ने आवामहे तानो मृडादये दृशे उपास्मै गायतारपलानायेन्दावे अभिधेवान् यक्षते ये त्वा इहत्ते मगवन्नवर्धन्येषां आरिभोजे गैष्टौ ये त्वा नूनमादन्तविप्राकृपेन्द्रसोमग्गसगानो मरुद्भिः गणिट्टाग्रसहादे दुरायामन्द्रवोलिष्टो गुलाभिमानः अवर्धन्निन्द्रं भरतच्छिरत्रामादायद्देवं तदनन्दनिष्ट आधूना इन्द्रवृत्तान्नस्मागामर्थमागाहि
महामहेभिरोदभिः तवेन्द्रप्रदोद्दशभिविश्वादस्पृधाः अदत्तिहाजानिता विद्वतो राजत्वं तोर्यरतुल्चतुः अनोदयजुष्पन्दरयन्दमयदच्छोरयजुषण्णमातरा विश्वास्ते स्पृदस्तदयन्तमन्यवे वृत्तं यदेन्द्रदोर्वासे सम्भोदं बोधं चित्रकेतु प्रभानाभान् सम्भान ज्योतिर्भागस्तेरस्वानादवर्गस्तवन्न मिदवन्न रजनो रजमानशोभनशोभमान कल्याणः
చూచుచున్నావా అవతరించినావా భూమిలో అలమేలు మంగ తల్లి ఆ
त्वं व्रजं तदे भद्रायं विश्ववारकवरधपुराम् कविमे यक्षसि प्रयुज्य इन्द्रावायो जमे दता उपप्रयो विरागतम् इन्द्रावो वामुसन्तिः मित्रगहो वे पूतदक्षं वरोणं च रसादासं धियं गतासेग्रसादन्ता तस्रायुवाकावस्वतारा सत्यावृत्तवर्षः आजादग्रुद्रवर्तने तं प्रत्नतायं वेणश्चोदयते विदद्यते शरमारुग्रमग्निर्महिपाधः पौर्व्यग्रसद्यक्तः अक्रन्नयसुतध्यक्षारानामच्चारवं प्रथमाजानदीगात् न हि स्पदमवेदन्नन्यमस्माद्वैश्वानर पूरयेतारामग्नेः हेमेनमृदन्नमृता अमत्यं वैश्वानरं क्षयत्रादित्याय देवाः उग्रावे गणनामदायन्द्राग्ने आवामहे तानो मृलातये दृधे उपास्मै गायता नरः पवामानायेन्धावे यक्षते ये त्वा इहत्ते भगवन्नवर्धन्येषाम्बरे आदिवो एकयष्टौ ये त्वा नूनमानुमदन्ते विप्राट्पिपन्ध्रतो मग्रसगानो मरुत्वेः जनिष्ठा उग्रस्सखासे तुराजा मन्त्रवो जष्टो बगुलाभिमानः अवर्धन्निन्द्रं मरुदस्य तत्रा माता यद्वीरं ददनद्दनिष्ठा आतो नायन्द्रवर्त्रहन्नस्माकमर्दमागाहि महान्महेभिरोतिभिः प्रतोत्तिष्ठभिविश्वासिस्पुधाः अधस्तिहाजानिदा विश्वतो रासित्वं तोर्यतर्षतः अनोदय तुष्पन्तुरयन्तमयदक्षोणयजसन्नमातरा विश्वास्ते स्पदस्तदयन्तमन्यवे वृत्रं यजेन्द्रतोर्वासि यज्ञो देवानां प्रत्ययदिशं नमादित्यासो भवाता मृळयन्ताः आवोर्वासे सुमदर्वा विद्यातग्रहोच्छिद्या वारिवो वित्तरासात् अदब्धे विश्ववितप्वाजभिट्वग्रशिवेभिरद्यपरे पाहि नगयम् हिरण्यजग्पस्य पितायनं व्यासे रक्षामाकर्णो अगसग्गतये सता पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेवाय विद्महे विष्णुभद्राय धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं व्यङ्कटेश
वेङ्कटेश प्रयच्छ प्रयच्छ